एकोनविंशः परिच्छेदः। शरणस्थलान्तर्गत द्वादशविधलिङ्गस्थल प्रसङ्गः। अथ शरणस्थलम्। अगस्त्य उवाच स्थलभेदाः समाख्याताः। स्थलभेदाः समाख्याताः। प्राणलिङ्गिस्थलाश्रयाः। प्राणलिङ्गिस्थलाश्रयाः। कथय स्थलभेदं मे। कथय स्थलभेदं मे। शरणस्थलसंश्रितम्। शरणस्थलसंश्रितम्। श्रीरेणुक उवाच शरणस्थलमाश्रित्य। शरणस्थलमाश्रित्य। स्थलद्वादशकं मया। स्थलद्वादशकं मया। उच्यते नाम सर्वेषाम्। उच्यते नाम सर्वेषां। स्थलानां शृणु तापसा। स्थलानां शृणु तापसा। पूर्वम् दीक्षापादोदकं पूर्वम्। शिक्षापादोदकं ततः। शिक्षापादोदकं ततः। ज्ञानपादोदकं चाथ। ज्ञानपादोदकं चाथ। क्रियानिष्पत्तिकं ततः। क्रियानिष्पत्तिकं ततः। भावनिष्पत्तिकं चाथ। भावनिष्पत्तिकं चाथ। ततः प्राणनिष्पत्तिकं ततः। पिण्डाकाशस्थलं चाथ। पिण्डाकाशस्थलं चाथ। बिन्द्वाकाशस्थलं ततः। बिन्द्वाकाशस्थलं ततः। महाकाशस्थलं चाथ। महाकाशस्थलं चाथ। क्रियायाश्च प्रकाशनम्। क्रियायाश्च प्रकाशनम्। भावप्रकाशनं पश्चात्। भावप्रकाशनं पश्चात्। ततो ज्ञानप्रकाशनम्। ततो ज्ञानप्रकाशनम्। स्वरूपं पृथगेतेषाम्। स्वरूपं पृथगेतेषां। कथयामि यथा क्रमम्। कथयामि यथा क्रमम्। अथ दीक्षापादोदकस्थलम्। दीक्षयापगतद्वैतम्। दीक्षयापगतद्वैतम्। यज्ञानं गुरुशिष्ययोः। यज्ञानं गुरुशिष्ययोः। आनन्दस्यैक्यमेतेन। आनन्दस्यैक्यमेतेन। दीक्षापादोदकं स्मृतम्। दीक्षापादोदकं स्मृतम्। अथवा पादशब्देन। अथवा पादशब्देन। गुरुरेव निगद्यते। गुरुरेव निगद्यते। शिष्यश्चोदकशब्देन। शिष्यश्चोदकशब्देन। तयोरैक्यं तु दीक्षया। तयोरैक्यं तु दीक्षया।
परमानन्द एवोक्तः परमानन्द एवोक्तः पादशब्देन निर्मलः पादशब्देन निर्मलः ज्ञानं चोदकशब्देन ज्ञानं चोदकशब्देन तयोरैक्यं तु दीक्षया तयोरैक्यं तु दीक्षया परसंवित् प्रकाशात्मा परसंवित् प्रकाशात्मा परमानन्द भावना परमानन्द भावनाम् अधिगम्य महायोगी अधिगम्य महायोगी न भेदं क्वापि पश्यति न भेदं क्वापि पश्यति देशकालाद्यवच्छेद देशकालाद्यवच्छेद विहीनं नित्यनिर्मलम् विहीनं नित्यनिर्मलम् आनन्दं प्राप्य बोधेन आनन्दं प्राप्य बोधेन नान्यत् काङ्क्षति संयमी नान्यत् काङ्क्षति संयमी ज्ञानामृतमपि स्वच्छम् ज्ञानामृतमपि स्वच्छम् गुरुकारुण्यसम्भवम् गुरुकारुण्यसम्भवम् आस्वाद्य रमते योगी आस्वाद्य रमते योगी संसारामयवर्जितः संसारामयवर्जितः इति दीक्षापादोदकस्थलम्